ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं भरते कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्ते भेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतो वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारती तीर्थविद्यारण्यमुनीश्वरो नत्वा श्री भारती तीर्थ विद्यारण्यमुनीश्वरौ अधीमहे पञ्चदशीं कैवल्यपदसिद्धये अधीमहे पञ्चदशीं कैवल्यपदसिद्धये। महावाक्य विवेक प्रकरणम्। ये नेक्षते शृणोतीदं जिघ्रति व्याकरोति च ये नेक्षते नेक्षते शृणोतीदं जिघ्रति व्याकरोति च स्वाद्वस्वादो विजानाति तत्प्रज्ञानमुदीरितम्। स्वाद्वस्वादो विजानाति तत्प्रज्ञानमुदीरितम्। चतुर्मुखेन्द्रदेवेषु मनुष्याश्वगवादिषु चतुर्मुखेन्द्रदेवेषु मनुष्याश्वगवादिषु चैतन्यमेकं ब्रह्मातः प्रज्ञानं ब्रह्ममय्यपि। चैतन्यमेकं ब्रह्मातः प्रज्ञानं ब्रह्ममय्यपि। परिपूर्णः परात्मा देहे विद्याधिकारिणी। परिपूर्णः परात्मास्मिन् देहे विद्याधिकारिणि। बुद्धेः साक्षितया स्थित्वा स्फुरन्नहमितीर्यते।
बुद्धे बुद्धेः साक्षितया साक्षितया स्थित्वा स्थित्वा स्फुरन्नहमितीर्यते स्फुरन्नहमितीर्यते। स्वतः पूर्णः परात्मात्र ब्रह्मशब्देन वर्णितः। ततः ततः पूर्णः परात्मात्र परात्मात्र ब्रह्मशब्देन ब्रह्मशब्देन वर्णितः वर्णितः। अस्मीत्यैक्यपरामर्शस्तेन ब्रह्म भवाम्यहम्। अस्मीत्यैक्यपरामर्शस्तेन अस्मित्यैक्यपरामर्शस्तेन ब्रह्म ब्रह्म भवाम्यहम् भवाम्यहम्। एकमेवाद्वितीयं सन्नामरूपविवर्जितम्। एकमेवाद्वितीयं एकमेवाद्वितीयं सन्नामरूपविवर्जितम् सन्नामरूपविवर्जितम्। सृष्टेः पुरादुनाप्यस्य तादृक्त्वं तदितीर्यते। सृष्टेः सृष्टे पुराधुनाप्यस्य पुराधुनाप्यस्य तादृक्तं तादृक्त्वम् तदिरीर्यते। तदीर्यते श्रोत्रर्देगेन्द्रियातीतं वस्त्वत्र पदेरितम्। श्रोतृहृदयेन्द्रियातीतं श्रोत्रुदेहेन्द्रियातीतं वस्त्वत्तत्त्वं वस्त्वत्तं पदेरितम् पदेरितम्। एकता ग्राह्यते सीति तदैकमनुभूयताम्। एकता एकदा ग्राह्यते ग्राह्यते सीते सिद्धि तदैक्यमनुभूयताम् तदैक्यमनुभूयताम्। एतत् प्रकरणं महावाक्य विवेकप्रकरणम् एकं लघु प्रकरणम्। अस्मिन् प्रकरणे अष्टश्लोकाः एव सन्ति। वेदान्तेषु सिद्धेषु वाक्येषु चत्वारि महावाक्यानि प्रज्ञानं ब्रह्म, अहं ब्रह्मास्मि, तत्त्वमसि, तथा अयमात्मा ब्रह्म इति एतेषां महावाक्यानाम् अर्थविचारः अस्मिन् प्रकरणे क्रियते। अस्माभिः दृष्टम् आद्य श्लोकद्वये, इत्युक्ते प्रथम श्लोके तथा द्वितीय श्लोके प्रज्ञानं ब्रह्म इति ऐतरेय उपनिषत् वाक्यस्य चर्चा अभवत्। प्रथम श्लोके प्रज्ञानं किम् इति उक्तं, द्वितीय श्लोके प्रज्ञानं ब्रह्म इति उक्तं। प्रज्ञानं ब्रह्म इति ऋग्वेदीय ऐतरेय उपनिषद महावाक्यस्य वर्ण चर्चा अर्थः अत्र वर्णितः अभवत्। तृतीय श्लोके तथा चतुर्थ श्लोके अहं ब्रह्मास्मि इति यजुर्वेदस्य बृहदारण्यक उपनिषदि अहं ब्रह्मास्मि इति महावाक्यं दृश्यते। तस्य अर्थः वर्णितः अस्ति। तृतीय श्लोके अहम् इति पदस्य कोऽर्थः इति उक्त्वा चतुर्थ श्लोके ब्रह्मपदस्यापि अर्थः प्रदर्शितः अस्ति। पंचम श्लोके तथा षष्ठम श्लोके तत्त्वमसि इति महावाक्यस्य चर्चा अस्ति। तत्र तत् त्वम् असि इति वाक्ये त्रीणि पदानि सन्ति। अस्माभिः एतावत् पर्यन्तं दृष्टं गतवर्गे षष्ठतम श्लोकपर्यन्तं दृष्टवन्तः। तत् त्वम् असि इति त्रीणि पदानि सन्ति महावाक्ये, तत्त्वमसि महावाक्ये। प्रसिद्धवाक्यम् एतत् वाक्यं छान्दोग्य
उपनिषद वाक्यम सामवेदीय छांदोग्य उपनिषद वाक्यम तत् त्वम् असि तत् इति पदस्य कोऽर्थः तदर्थम् आचार्येण अत्र उक्तम् अस्ति तदेव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इति प्रसिद्धवाक्यम् अस्ति एकमेव एकम् एव अद्वितीयम् एकमेवाद्वितीयम् एकम् एव अद्वितीयम् इति त्रीणि पदानि सन्ति तेन तैः भेदत्रयस्य निषेधः कृतः स्वगतभेदः सजातीयभेदः विजातीयभेदः इति भेदाः त्रयः सन्ति दृश्यते लोके लोके दृश्यते तद्वत् ब्रह्मणि भेदाः न सन्ति ब्रह्म तु एकम् एव अद्वितीयम् स्वगतभेदः नास्ति इत्युक्ते ब्रह्मणः अवयवाः न सन्ति ब्रह्म न तु अवयवी तस्य ब्रह्मणः अवयवाः न सन्ति अन्य ब्रह्म अपि नास्ति विरुद्ध अन्य अथवा विजातीय भिन्नजातीय ब्रह्म अपि नास्ति तदेव एकम् एव अद्वितीयम् इति त्रीणि इति त्रिभिः पदैः निषेधः कृतः भेदत्रयम् क्रमेण कृतः स्वगतभेदस्य निषेधः एकमिति पदेन सजातीय भेदस्य निषेधः एव इति पदेन विजातीय भेदः नास्ति ब्रह्मणि तत् अद्वितीयम् इति पदेन कृतः अतः एकम् एव अद्वितीयम् इति त्रीणि पदानि अतः ब्रह्म सत् ब्रह्म नाम रूप विवर्जितम् ब्रह्मणि नाम नास्ति रूपम् अपि नास्ति नाम रूप सत्त्वं ब्रह्मणि नास्ति कदा सृष्टेः पुरा सृष्टेः पूर्वं ब्रह्मणि नाम वा रूपं वा नास्ति नामरूपात्मकं प्रपञ्चः तु सृष्टेः पश्चात् एव इदानीमेव अधुना एव दृश्यते पूर्वं सृष्टेः पूर्वं केवलं ब्रह्म एव आसीत् किम् अभवत् ब्रह्मणः परिवर्तनेन एतत् जगत् सृष्टं भवति वा न यथा पूर्वं सृष्टेः पूर्वं ब्रह्म आसीत् तद्वदेव सृष्टेः पश्चादपि ब्रह्म एव आसीत् यत् जगत् दृश्यते नामरूपात्मकं जगत् तत् मिथ्या एव ब्रह्म एव सदा आसीत् सृष्टेः पुरापि सृष्टेः पश्चादपि अधुनापि ब्रह्म एव तादृक्त्वं तत् इति पदेन ब्रह्म लक्षितं भवति तत् ब्रह्म ईर्यते निर्विशेषं ब्रह्म तद्ब्रह्म निर्विशेषं ब्रह्म इति तत्पदस्य अर्थः उक्तः अस्ति पंचमश्लोके तत् त्वम् असि इति महावाक्यस्य तत्पदस्य अर्थः तत् इत्युक्ते ब्रह्म इत्यर्थः तत् ब्रह्म सत् सदैव सौम्य इदमग्र आसीत् षष्ठतम श्लोके त्वं पदस्य अर्थः उक्तः अस्ति तथा असि पदस्यापि
देहेन्द्रियातीतं श्रोतुः देहेन्द्रियातीतं वस्तु अस्ति तत् त्वं श्रोतुः वेदांत वाक्यस्य श्रवणं यः करोति सः श्रोता श्रोतुः श्रोतुः देहेन्द्रियातीतं भिन्नम् इत्यर्थः अतीतं देह इंद्रिय देहात् भिन्नः इंद्रियैः भिन्नः श्रोतुः इति पंचमी अर्थे प्रयुज्यते पंचमी श्रोतुः भिन्नं यत् वस्तु अस्ति सद्वस्तु तत् त्वं त्वम् इति पदेन ईरितम् अस्ति उक्तम् अस्ति त्वम् इति त्वं पदस्य अर्थः अतः त्वम् इति श्रोतुः देहेन्द्रियाभ्यः अतिरिक्तः अतीतं यत् चैतन्यम् अस्ति वस्तु अस्ति तत् त्वम् इति शब्देन उक्तः अस्ति अतः तत् अस्ति तत् सत् ब्रह्म अस्ति देहेन्द्रियातीतं वस्तु त्वम् अस्ति भवतु तयोः कः सम्बन्धः तत् त्वम् असि इति असि पदेन अत्र एकत्वं प्रतिपादितम् अस्ति एकता ग्राह्यते असि इति पदेन तत् ब्रह्म त्वम् असि तत् यत् तत् ब्रह्म तत् त्वं त्वमेव इति तत्पदेन तत्पदेन यत् सत् उच्यते ब्रह्म उच्यते तद्ब्रह्म त्वमेव इति देहेन्द्रियातीतं श्रोतुः चैतन्यं त्वम् इति यत् सत् इति उच्यते तत्पदेन तत्सत् त्वं चित् त्वं चैतन्यम् अतः सत् चित् तयोः कः भेदः भेदः नास्ति सदैव चित् चिदेव सत् तत् चित् यत् सत् सत् तत् चित्तेव चैतन्यमेव यदि सत् चित् न भवति इत्युक्ते यदि सत् चित् इति न प्रदर्शितः भवति तर्हि संसारस्य निवृत्तिः न भवति कथं भवति न भवति संसारस्य निवृत्तिः न भवति तत् इति तत्तु सत् इति तत् बुद्धौ परोक्षतया वर्तते सत् घटः सन् पटः सन् सन् अस्ति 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 इति बुद्धौ परोक्षतया एव तस्य सतः अवगतिः भवति परोक्षतया किन्तु किन्तु चैतन्यं ब्रह्म तु अपरोक्षं नित्य अपरोक्षम् अतः चैतन्य अपरोक्ष सिद्ध्यर्थम् एव सत् चित्तेव इति प्रदर्शनम् आवश्यकं भवति नो चेत् अपरिचिन्नत्वं चिन्नत्वं न लभ्यते बुद्धौ अतः साक्षी नो चेत् साक्षी चैतन्यस्य परिच्छिन्नत्वं साक्षी चैतन्यस्य परिच्छिन्नत्वं बुद्धौ भवति ततो
विपर्यय अवगतिः। अतः सदैव चित् इति उक्ते ब्रह्मणः अपरोक्षत्वं निषिद्धः भवति। तद्ब्रह्म अहमस्मि तत् अहम् इति परोक्षतया यत् अनुभूयते अहं चित् चित् इति चित् चित् सतेव सत् चित् एव इति। अतः चित् एव सत् इति अनेन इत्यनेन परोक्षत्व निवृत्तिः भवति। सदैव चित् इति अवगत्य अपरोक्ष परोक्षत्वस्य निवृत्तिः भवति। अतः परिच्छिन्नत्व निवृत्तिः तथा परोक्षत्व निवृत्तिः। परिच्छिन्नत्व निवृत्तिः चिदेव सत् इति अवगत्य परोक्षत्व निवृत्तिः सदैव चित् इति अवगत्य भवति। परोक्ष निवृत्त्या इत्युक्ते अपरोक्षत्वम्। यत् सत् अस्ति तदेव चित्। पूर्वं सत् परोक्षम् अस्ति। अपरोक्षत्वेन सतः परोक्षत्वं निषिध्यते। अतः अपरोक्षत्वं सिद्ध्यति। तद्वत् चैतन्यं देहेन्द्रियादिभिः परिच्छिन्नत्वं दृश्यते। चैतन्ये चिति परिच्छिन्नत्व निवृत्तये इत्युक्ते सर्वगतत्व प्राप्तये बुद्धौ सर्वगतत्व ज्ञानं प्राप्तये यत् सत् अस्ति तदेव चित्। यत् चित् अस्ति तदेव सत्। चित् एव सत् इति अनेन परोक्षत्व निवृत्तिः इत्युक्ते यथा सत् अस्ति सर्वगतत्वं सत् अस्ति तदेव चित्। चिदपि चिदपि सर्वव्यापी इति। देहेन्द्रियादिभिः परिच्छिन्नत्व इव दृश्यते चित्, किन्तु चित् सत् एव इति ज्ञानेन परिच्छिन्नत्व निवृत्तिः भवति। अतः एव महावाक्ये सत् चित् तत्पदेन सत् त्वं पदेन चित् इति पदद्वयोः असिपदेन एकत्वं दृश्यते, एकता ग्राह्यते इति। अतः तत् ऐक्यम् अनुभूयताम्। मुमुक्षुभिः ऐक्यम् अनुभूयताम्। जीवब्रह्मणोः ऐक्यम् अनुभवन्तु इति आचार्यः आशास्ते। एतत् पर्यन्तं दृष्टवन्तः। अन्ते एकं क्रियापदमपि अस्ति, प्रत्यायते इति अस्माभिः दृष्टम्। अत्र अस्ति प्रत्यायते, शिष्यं प्रति प्रत्यायते। प्रत्यायते इति पदस्य व्युत्पत्ति कथं भवति इति उक्तं। प्रति इन् गतो इति धातोः निष्पद्यते प्रत्यायते आत्मनेपदी धातु। प्रति आपूर्वक इन् निजन्त प्रत्यायते बोध्यते इत्यर्थः। एतद् विषये चर्चा अस्माभिः क्रियते। प्रत्यायते इति कः धातुः, कथम् एतत् क्रियापदं निष्पद्यते इति। इन् गतो इति धातोः निजन्तरूपं प्रतिपूर्वक प्रति आपूर्वक निजन्त धातोः कर्मणि प्रयोगे। तो कर्मणि प्रयोगे इन् गतो इति परस्मैपदी एव, किन्तु आत्मनेपदे प्रयुज्यते उपसर्गेण। शिष्यं प्रति आचार्यः प्रत्यायते इति आह। प्रत्यायते इति आह। शिष्यं प्रति प्रत्यायते। पदार्थद्वय ऐक्यं
प्रत्यायते चिन्तयामि कर्मणि प्रयोगः वाक्ये कर्मणि प्रयोगः कर्मवाच्यमेव प्रत्यायते इति एतत् पदस्य उत्पत्तिरपि दृष्टः इदानीं सप्ततम श्लोकः अन्तिम महावाक्यम् इत्युक्ते चत्वारि चतुर्थमहावाक्यम् अस्ति चतुर्थमहावाक्यम् किं तत् वाक्यं चतुर्थमहावाक्यम् अयमात्मा ब्रह्म इति अथर्ववेदीय महावाक्यम् अस्ति तद्विषये अन्तिमश्लोकद्वये चर्चा अस्ति अयमात्मा ब्रह्म इति वाक्यं कस्याम् उपनिषदि वर्तते माण्डुक्य उपनिषदि अथर्ववेदस्य माण्डुक्य उपनिषदि अयम् आत्मा ब्रह्म इति महावाक्यं विद्यते अस्मिन् वाक्ये अपि त्रीणि पदानि सन्ति अयम् आत्मा ब्रह्म इति अयम् इति पदस्य अयम् इति शब्दः इदं शब्दस्य प्रथमा विभक्ति एकवचन रूपम् अयम् इति अयमात्मा ब्रह्म इति अयमात्मा इति पदयोः अर्थः अस्मिन् श्लोके सप्ततमश्लोके उच्यते इदानीं पश्यामः स्वप्रकाशापरोक्षत्वम् अयमित्युक्तितो मतम् स्वप्रकाशापरोक्षत्वम् अयमित्युक्तितो मतम् अहङ्कारिदेगान्तात् प्रत्यगात्मेति गीर्यते अहङ्कारादिदेहान्तात् प्रत्यगात्मेति गीयते पूर्वं मया उच्यते एकं मुख्य विषयः एकः मुख्यविषयः उच्यते सत् चित् hope you all understand that important I tell the same thing in English sat and chit sat is shatranta asdatoho shatranta rupam sat san santo santah स्त्रीलिंगे अपि प्रयुज्य सती सत्यो सत्यः नपुंसकलिंगे तत् सती सन्ति इति शत्रन्त रूपम् घटः अस्ति घटः सन् पटः अस्ति पटः सन् एवरीथिंग इज अस्ति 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 the astitvam cannot be taken away from a vishaya from an object object can be destroyed but astitvam cannot be destroyed you can destroy a pot is the pot is gone but the pot pieces or clay is there clay asti mrit asti mrit is also destroyed then anuhu asti paramanuhu asti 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 eva that asti is all pervasive gate drishyate gataha asti that asti is there in gata that asti is there in each and every vastu that asti that sat that isness that is what sat which is all pervasive unlimited aparichinnam sat the sat brahma that is brahma which is aparichinnam so tad iti padena sat
abhigitam bhavati. Tat sat chit when we say, but chit is enclosed by, Chaitanyam is enclosed by this Sharir Manasangata. By equating chit with sat, sat is, it is all pervasive, it is sarvavyapi Brahma. Therefore, parichinnatvam of chit is negated. Parichinnatvam of Chaitanyam is negated. Chaitanyam cannot be enclosed by this Sharira Manasangata. It seems to be enclosed by this body mind sense complex. Like a pot is encloses a space as it were. Space cannot be enclosed. The unenclosable space is as though enclosed by the walls of the pot. So too the Chaitanyam which is unenclosable, which cannot be conditioned, unconditionable, is made condition as it were by this Sharir Manasangata. Because Sat, that Chit is Sat, therefore all pervasive. Therefore we have to recognize the all pervasiveness of Chit. Because of the Sharira Mana, Abhimana with the Sharira Manasangata, I am so and so. This I is limited to up to this periphery of this Shariram body. Ahankara. I is not only limited up to the walls of the Shariram, it extends to the other person, to the whole world, to the whole Jagat. Then it is Sat alone. What else it is? Therefore, Parichinnatva Nivrittihi Bhavati Yada Chit Sat iti Jnanam iti Avagatihi Bhavati Tarhi Parichinnatva Nivrittihi. Then this Sat, then this Chitta is which is Parokshamba, Pratyakshamba, Aparokshamba. Chitta, Chaitanyam, Atma, which is can never be Pratyaksha Vishaya. Na tatra chakshu gacchati, na vag gacchati, no mano na vidmaha. Yena prana praniyate, yena avar manomatam. How can Chaitanyam be a Pratyaksha Vishaya? It is not Pratyaksha Vishaya. It is Paroksha. If it is Paroksha, Surgavati, Edi Chaitanyam Chit Parokshaha Bhavati. Swargaha tu Nitya Parokshaha, Tadvat Chaitanya Nitya Parokshaha, na Aham iti Sarvada Spurati, Tauktam Dakshinamurti Stotre. Aham iti Spurataha, Spurati. Ataha Chaitanyam Nityaham, Chaitanyam Atma, Nitya Aparoksham. Nitya Aparoksham Chitta. And that Sat is Sat, when we say it is generally it is Paroksha, something remote, which has to be known, which has to be accomplished. It is not Paroksha, it is Aparoksha. Tadartham, that Sat to be understood as Chitta. It is Paroksha, it is Aparoksha. It is myself. Tadarthameva Sat Chit. Etayoho Abhinatvam. Abhinatvam Pradashitam. Abhinatva Pradashitaya Aikya Asiti Padena Tatatvam Asiti Padena Aikyam Drishyate. Tatatvam Asi. Tatpadena Sat Chitpadena Tampadena Chit. Sachitoho Vedaha Nasti Asiti Padena Ekata Gragyate. It's what it's said in Sanskritam. It's important point. Now in this shloka, 7th shloka, Swaprakasha Aparokshatvam.
अपरोक्षत्वम् अयम् अयम् इति उक्तितः उक्तितः वच् धातोः थिन् इति कृत् स्त्रीलिङ्ग कृत् प्रत्ययं योजयित्वा उक्तिः यथा सूक्तिः अस्ति सूक्तम् सूक्तम् सूक्तिः सूक्तिः स्त्रीलिङ्ग प्रत्ययः उक्तिः तसिल् प्रत्ययं योजयित्वा तदि तदित प्रत्यय तसिल् उक्तितः इति रूपं निष्पद्यते उक्तितः इति युक्ते वचनात् अतः अयम् इति वचनात् अयम् इति वचनात् मतं किं मतम् अभिप्रेतं भवति स्वप्रकाश अपरोक्षत्वम् अयम् आत्मा ब्रह्म इति महावाक्ये अयम् इति पदमस्ति अयमात्मा इति पदयोः अर्थः एव अत्र वर्ण्यते अस्ति अत्र वर्ण्यते अयम् इति पदस्य अयम् इति पदेन अयम् इति वचनात् उत्थितः वचनात् किम् अभिप्रेतं भवति किं मतं भवति मतमित्युक्ते अभिप्रेतं स्वप्रकाश अपरोक्षत्वम् स्वप्रकाश अपरोक्षत्वम् आत्मा स्वप्रकाशः स्वयं प्रकाशः अतः स्वयं प्रकाशः आत्मा अपरोक्षः भवति स्वप्रकाशत्वं स्वप्रकाश अपरोक्षत्वम् आत्मा स्वप्रकाशः अतः अपरोक्षः तदेव अयम् आत्मा अयमिति पदेन अयम् आत्मा आत्मा चैतन्यं स्वप्रकाश चैतन्यं तत् अपरोक्षं च इति अभिप्रेतं भवति स्वप्रकाश अपरोक्षत्वं तत् तदात्मा कुत्र अस्ति अन्योन्तर आत्मा इति यथा तैत्तिरीयोपनिषदि उक्तम् अस्ति अन्यो अन्नमयात् अन्योन्तर आत्मा अन्नमयः प्रथमम् उक्त्वा अनन्तरम् अन्योन्य आत्मा प्राणमयः अन्योन्तर आत्मा मनोमयः अन्योन्तर इत्युक्ते अन्यः भिन्नः प्रत्यक् प्रत्यक् इति स्टार्टिंग फ्रॉम अहंकारादि देहांतात् अहंकारः आदिः आरभ्य प्राण मन इंद्रियादि देह संघातस्य अहंकारादिः देहः अन्तः यस्य अहंकार देहान्तः यत् अहंकार देहांतात् पंचमी अहंकार देहांतात् तस्मात् प्रत्यगात्मा इति गीयते कथ्यते अहंकार अहंकारादि देहांतात् अहंकार इत्युक्ते अहम् इति अंतःकरणम् आरभ्य देह स्थूल देह पर्यन्तं यः संघातः शरीर मन संघातः अस्ति तस्मात् प्रत्यगात्मा प्रत्यक अधिष्ठानतया साक्षितया अधिष्ठानतया आत्मा वर्तते गीयते कथ्यते प्रथम वाक्ये अयं पदस्य अर्थः अयम् इति युक्ते अयम् इति पदेन स्वप्रकाश अपरोक्षत्वम् आत्मा इत्युक्ते प्रत्येगात्मा अहंकारादि देहांतात् अधिष्ठानतया वर्तते साक्षितया वर्तते आत्मा अयम् आत्मा अयं शब्देन सप्रकाशत्वं परोक्षत्वम् उक्तमस्ति प्रत्यगात्मा इति पदेन अंतःकरणम् अहंकार इत्युक्ते अंतःकरणम् प्राणः इन्द्रियाणि
अहङ्कारात् आरभ्य देहपर्यन्तं स्थूलदेहपर्यन्तम् इति सर्वेषाम् अन्तः प्रत्यक् प्रत्यक् आत्मा इति अयम् आत्मा इति गीयते कथ्यते उच्यते. So this Atma is Swaprakasha Atma, Aparoksha Atma. Ayam iti uktitaha Swaprakashatvam, Aparokshatvam cha. Atma is neither Pratyaksha nor Paroksha, it is ever Aparoksha. So, therefore, Atma is myself. Because of me, everything is illumined. But I cannot be illumined by anything. I illumine all the Pramanas. And Pramanas cannot, by Pramanas I cannot know. Because it is not required, because it is Aparoksha. So it is not known by any Pramanas. No Pramanas are required. In fact, Atma is that which Atma handles all the other Pramana. Other Pramanas do not have access to me. Aham iti antaspurantam sada suprakashaha. What Pramana are required to know that Aham, including Shastra Pramanam. Ataha Pramanehi na Atmanaha gocharatvam nasti. Aham Satchit Anandaha Suprakashatvena Aparokshaha Aham Atma Pratyek Tat Pratyek. Taha Atma Pratyek. Aparoksha means immediate. Pratyek means that is which is Pratyek Atma. So Pratyek Atma, Aparoksha Atma meaning that immediate. Immediate means there is no gap. No gap between me and the knowledge. No gap, no space in terms of time or no space wise also. It is Aparoksha. I am Atma. It is myself. So that is Aparoksha Jnana. And it is self-evident, self-existent, self-evident, all the time evident. It need not be made evident. It cannot be also by other Pramanas. Where is this Atma, this Ayam iti, Saprakashatam Aparokshatam Uchyate, that this Atma where it is Pratyaka. It means it transcends this Ahankara, Manaha, etc. It transcends. Pratyak really means innermost. It is Pratyanj Shabda. Pratyanj Shabda can be declined in all the genders. Atma iti Pullinga Shabda atahe Pratyak iti. Pratyakcha asau Atma, Pratyak Atma. Innermost. Atma to Sarvagataha. Katam asti Pratyak Sharirasya Pratyak. Pratyak means Atitaha. Ityartaha. Not conditioned by the Shariram. Starting from Annamaya, Pranamaya, Manomaya, Vijnanamaya, Anandamaya. So not conditioned by Pratyaka. So every kosha has to be dismissed. Pratyaka. Then finally, that what is there after Panchakosha Viveka, yet Sakshitaya Vartate, Adhishtanataya Vartate, Saha eva Pratyakiti Padina Uchyate Atma. I am Atma, Pratyahatma. So I am Atma Varnitaha Asti. Danim, Tika. Karma Praptasya, after having discussed all the three Upanishads, three Vedas, Rig Veda, Rigvediya Mahavakyam, Samavediya Mahavakyam, Yajurvediya Mahavakyam, Idanim, Antime, Atharvana Veda Mahavakyasya, Atharma Veda Mahavakyasya, Mandika Upanishadi Vartamanasya Mahavakyasya, Vardanam Kriyate, Atah Krava Praptasya, Atharvana Veda Gatasya, in order, final Veda, last Veda, Atharvana Veda, Atharva Veda Gatasya, that Vakya which is there in Atharvana Veda, Ayam Atma Brahma iti Vakyasya,
artham, the meaning of the vakya. Vyachikishuhu, vyakyatum ichuhu. Chikishuhu kartum ichuhu. Vipurvaka vyachikishuhu. Vyakyanam kartum ichuhu. Ado, ayamatma iti padadvayena virakshitavartam kramena darshati. Desiring to do vyakyanam on this, first in the beginning, padadvayena, that ayamatma iti padadvayena, that vivakshitam the artham, the meaning which is intended, that is kramena, in order, the acharya shows. Saprakasha iti. Ayamiti yuktitaha. Ayamiti shabdena. Uktitaha is Vachana Tadvat. It is Sarvadhatukatya, so we can take Tritiya Artha also. Shabdena, Ayamiti Shabdena. Uktaha, that which is told, or that by which it is told. Tin Pratyaya. Therefore, Shabdena. Tikakara takes Uktitaha as Shabdena, that by which is told. Uktitaha. Saprakasha Parokshatvam. Saprakashena Aparokshatvam. Matam, that is Abhimatam, Abhipraya. Adrishtadivat Nitya Parokshatvam Gatadivat Drishyatvam cha Vyavartayitum Visheshadvayam iti Bodhavyam, to be understood. Two Visheshadvayam, Saprakashatvam and Aparokshatvam, two Visheshanas are used. Why it is? Because in order to Vyavartayitum, in order to exclude, in order to remove, in order to dismiss, Vyavart Adrishtadivat. Adrishtadivat Nitya Parokshatvam. Nitya Parokshatvam is Swarga, etc. Nitya Paroksha. Papa Punya Paroksha. Adrishta, not seen. So therefore, then Gatadivat Drishyatvam. Gatadivat it is Drishyatvam Pratyakshatvam. Therefore, Atma is not Nitya Paroksha, ever remote, or Atma is not Pratyaksha Vishaya. So therefore, in order to remove this notion with regard to Atma, because this is the notion generally we have, therefore, Vyavartayitam Atar Visheshara Dvayam Prayujyate, Ataha Visheshara Dvayam Asti iti Bodhavyam. Dehadishu api Atma Shabda Prayoga Darshanat, Atra Atma Shabdena Kim Vivakshitamiti Akanshayam Aha. The word Atma is used in the Shastra in many places, meaning different things. In fact, Atma, the word is used to mean Deha also. Therefore, Deha, etc. Antakarnam also sometimes referred to as Atma. Indriyas also. Therefore, Atma Shabdena, what is Vivakshitam iti, with the intention, Akanshayam, Aha, Acharyaha, Aha, Ahankaraha, Ahankara iti. That is Ahankaraha Adihi Yasya. Beginning with Ahankara, Yasya, Prana, Mana, Indriya, Deka Sangatasya. Prana, Mana, Indriya, all Deha, all this Sangatasya, the assemblage of all, beginning with Ahankara. Saha Ahankara Distaha. Saha Ahankara Dihi. Saha Ahankara Dihi. Ahankaraha Adihi Yasya. Dehadi Indriya Sangatasya. Saha. And it is ending with Deha Antaha. Therefore, Deha Antaha Yasya Sangatasya. The assemblage is referred to as Ahankaradihi, beginning with Ahankara, or Dehantaha, Dehantasya. Dehantaha Yasya Sangatasya. Iti. Therefore, Dehantaha Ahankaradisya. So, Dehantascheti. Saha Dehantaha Ahankaradisya. Aso Dehantaha Ahankaradi Dehantaha. Iti both means same. It's Karmadharya Samasa. Because Ahankaradi is referring to Dehadi, Shariradi Manasangata, Sharira Manasangata. So Dehantaha is also referring to that. One is referring to Dehadi Sangata
by mentioning Ahankara as a beginning from Ahankara. Other one, Dehantaha, referring to the same Sharimana Sangata, ending with the Deha. Therefore, both are Bhaguvrihi, but referring to the same Sharimana Sangata. When these two Bhagurvigis are joined, they are joined by Karvadaraya. Therefore, Ahankara, Discha, Aso, Dehantascha, iti Ahankara, Dehantaha, तथा तस्मात् देहांतात् इति पंचमी विभक्ति तस्मात् प्रत्यक प्रत्यक that is atma adhishtanataya sakshitaya cha antaraha the word is used anyontara atma, that is the reference anyontara atma pranamaya antaraha iti te inner means not physically inner atitaha ityartha, not conditioned by that. इति गीयते अस्मिन् वाक्ये गीयते कथ्यते इति अर्थः. टीकाकार nicely says. Then the last shloka of this pranam. दृश्यमानस्य सर्वस्य जगतस्तत्त्वमीर्यते. दृश्यमानस्य सर्वस्य जगतस्तत्त्वमितीर्यते. ब्रह्म शब्देन तद्ब्रह्म स्वप्रकाशात्मरूपकम्. ब्रह्मशब्देन तद्ब्रह्म स्वप्रकाशात्मरूपकम्. ब्रह्म शब्दस्य अर्थः कः इति अत्र उच्यते. दृश्यमानस्य सर्वस्य जगतः तत्त्वम् ईर्यते. दृश्यमानस्य जगतः एतत् जगत् दृश्यमानं भवति. अस्माकं कृते इदं जगत् दृश्यमानम् अस्ति. यद्यपि जगत् दृश्यते तथापि मिथ्या एव. नामरूपात्मकं जगत् एतत् जगत् मिथ्या एव. सृष्टेः पुरा ब्रह्म, सृष्टेः पश्चादपि ब्रह्म एव जगत् रूपेण दृश्यते. अतः जगत् मिथ्या एव. अतः अस्य जगतः तत्त्वम् अधिष्ठानं तत्त्वम् अधिष्ठानरूपे यतो वर्तते तद् ब्रह्म तदेव तत्त्वम् ईर्यते. जगतः तत्त्वम् द रियालिटी ऑफ द जगत्. मिथ्याभूतस्य पदार्थस्य अधिष्ठानम् अबाधितं भवति. यथा शुक्तौ रजतः यथा शुक्तौ रजतः दृश्यते. शुक्तौ रजतः आरोपितः अस्ति. शुक्तौ रजतारोपः. शुक्तौ रजते आरोपिते रजतस्य शुक्तिः. यद्यपि तत्र शुक्तिः एव अस्ति तथापि शुक्तौ रजतः आरोपितः अस्ति. आरोपिते सति आरोपिते शुक्तिः रजतः इव दृश्यते. किन्तु तत्र किम् अस्ति? शुक्तिः एव अस्ति. शुक्तिः एव रजतस्य तत्त्वं. तद्वत् अत्रापि यद्यपि जगत् ब्रह्मणि आरोपितम् अस्ति किन्तु तत्र ब्रह्म एव अस्ति. तदेव तत्त्वम्. तत्र किम् अस्ति? रज्जुः एव अस्ति, न तु सर्पः. रज्जौ आरोपितः सर्पः यथा मिथ्या भवति तद्वत् ब्रह्मणि आरोपितः जगत् मिथ्या भवति. वास्तविकतया किम् अस्ति? रज्जुः एव अस्ति, शुक्तिः एव अस्ति. तद्वत् किम् अस्ति? ब्रह्म एव अस्ति. तद्ब्रह्म कदापि अबाधितं भवति. अतः जगत् तत्त्वम् ईर्यते, उच्यते इत्यतः ईर्यते. अतः ब्रह्म शब्देन तद्ब्रह्म
स्वप्रकाशात्मक रूपकम। स्वप्रकाश रूपः आत्मा ब्रह्म। तद्ब्रह्म तद्ब्रह्म ब्रह्म यत् अस्य जगतः यत् तत्त्वं वर्तते तत् ब्रह्म इति। अस्य जगतः यत् तत्त्वं वर्तते तत् महावाक्ये अयम् आत्मा ब्रह्म इति पदेन उच्यते। तद्ब्रह्म स्वप्रकाशं ब्रह्म इति। ब्रह्मशब्देन तद्ब्रह्म ईदृशं ब्रह्म स्वप्रकाशात्मक रूपकं ब्रह्म उच्यते। तद्ब्रह्म एव जगतः तत्त्वम्। जगतः तत्त्वम् अयमात्मा ब्रह्म। The meaning of the word Brahma, the truth of the Jagat is indicated by Brahma. Tattvam is the truth. This Jagat yadyapi drishyamanam bhavati kintu tattvam kim jagatah tattvam. Idam, by using the word idam Jagat, but what is the idam? Idam, when we say idam, referring to it is the Jagat which is pratyaksha vishaya. Sadeva Swami idam agre asit. There it is Sat eva sume idam agre asit. There also idam, that is Sat eva asti idam agre. So agre kim asit Brahma eva. Srishtehe pura Brahma eva. Srishtehe paschatapi Brahma eva. So therefore Brahma is all the time it is there. Therefore idam must be Brahma. This idam what is Dishyamanam Jagat, it is Aropita on Brahma. By Adhyaropitam it is. By Apavada, Tattvam Iryate, Tat Brahma is Swaprakashatmaka Rupakam. It is Swaprakasha Brahma, it is. By Apavada, it is known that Brahma is Swaprakasha and Atma is also Swaprakasha. So Brahma is Swaprakasha Atma. It is self-evident Chit. The Chit is Sat, Brahma. Therefore the Aikyam Pratipaditam Asti. In the Mandukya Upanishad, there were three types of Vyashti Prapancha and Samashti Prapancha is mentioned. But in Tattvabodha also we have seen the names. Vishva, Virat. In Kathopanishad as well as Mundaka also. This Vishva, Virat, Tejasa, Hiranyagarbha, Prajnaha, Ishvaraha. So Vishva and Virat, Vishwa referring to Vyashti, Virat referring to Samashti, Stula. So Stula, Vyashti Prapancha is Vishvaha, Stula Samashti Prapancha Virat, Tayoho Aikyam. Sukshma Vyashti Prapancha Tejasaha, Sukshma Samashti Prapancha Hiranyagarbha, Tayoho Aikyam. Tadvat Sukshma, Tadvat Karana Vyashti Prapancha Prajnaha, Karana Samashti Prapancha Ishvaraha. So for Tayoho Aikyam, at all levels it is one. Therefore Vishwa is between Vishwa and Virat. Upaditaya Bedaha Drishyate. Upaditaya Bedaha Drishyate into Vishwaha Virat eva. Tejasaha Tadvata Tejasaha Hiranyagarbha eva. Prajna Ishvara eva. Atma Brahma eva. And there is no Upadi. All these three are with Upadi. When Upadi is negated, Upadi is Adhyaropita. Apavadena, when Upadis are dismissed, then Atma Brahma eva. Therefore, Tadatma Brahma Shabdena Yet Brahma Uchite Tat Suprakasha Atma Suprakasha Atmaka Rupakam.
स्वप्रकाशः च असो आत्मा स्वप्रकाशात्मा स्वप्रकाश आत्मा रूपः यत् ब्रह्म तद् ब्रह्म स्वप्रकाश रूप स्वप्रकाशात्मक रूपकम् इति भगवद्गीता समासः. Therefore Brahma is स्वप्रकाश आत्मा. Brahma is Atma eva. So Brahma, which is Sat Brahma, which is Swaprakasha Atma, it is Atma, it is Chitta, it is myself. Therefore, I am the Adhisthana of this entire Jagat. Jagat Karanam Brahma Ahamasmi. So this is what is revealed. Aikyam is revealed by the Vakya, Mahavakya, I am Atma Brahma. The Tikakara. Brahmanadisho api Brahma Shabdasya Prayoga Darshanat Tat Vyavartanaya Atra Vivakshitam Artham Aha. The word Brahma is used to refer to Brahmana, etc. Therefore, what is the meaning? Otherwise, why should we Acharya discuss the Brahma Shabda, which is very well known, Prasiddaha Shabdaha. Therefore, Acharya discusses. Drishyamanasya iti asmin shloke. Drishyattvena yat drishyam tat mitya. Drishyatvad. Simple logic. That which is seen, which is perceived, because it is perceived, therefore it is mitya. Therefore, Drishyattvena mitya bhutasya sarvasya, the sarvasya, this jagataha, which is mitya bhuta, because it is drishyatvam, it is available for perception. Akashadeke jagataha tattvam. Starting from Akasha, it is the first element, first bhuta, then bhautika is just jagat. So Akashadeke jagataha tattvam adhishtanataya tat vadavadit tat badau baditvena cha. Badau abaditvena cha. Badau abaditvena cha. Paramarthikam Sachidananda Lakshanam. So Tad Brahma, which is that is Jagat, when it is Baditam, but Brahma is Abaditam. That is Paramarthikam. The Jagat is Baditam. But what about Jagat Tattvam Brahma, which is Abaditam? That is Paramarthikam, which is Sachidananda Lakshanam, Yatu Rupamasti Tat, that is alone is Brahma Shabdena, Iryate, Katyate, Ityartaha. Vakyartam Aha, Tad Brahma Giti. Yatu Uktalakshanam Brahma, Tad Brahma, Saprakashatma Rupam Swarupam Yasya Tat. So Swaprakashaha Atma Atma which Swaprakashascha so Atma Swaprakashatma. So Swaprakasha Rupam, that is Swarupam. Swaprakashatma is Atma Swarupam. Swarupam Swaprakashma Rupam Swarupam is the Swarupam of which, that is Brahma. Swaprakashatmaka Rupakam Brahma. The Bhaguri Samasa. That is Swaprakashatmaka Rupakam Saha Atma iti eva artaha. Swaprakashatmaka Rupam Brahma Saha Atma eva. I am Atma Brahma. Ityartaha. Iti Srimad Paramahamsa Parivrajakaacharya Shri Bharati Tirtha Vidyaranya Muni Varyan Kinkarena Ramakrishna Kya Vidusha Virachita Mahavakya Viveka Vyakya Samapta Iti Mahavakya Viveka Prakaranam. Next Prakaranam, Agriva Prakaranam, Deepa Prakaranam, Chitra Deepa Prakaranam. Asya Prakaranasya Saram Drishtva Deepa Prakaranasya Pravesham Kurmaha Agrima Kachaya. Om Purnamadav Purnamidam Purnat Purnamadachyate Purnasya Purnamadhaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Dhanyavada. ಧನ್ಯವಾದ ಶರಣ್ಜಿ. ಧನ್ಯವಾದ.